हरिओम। मम नाम मार्सिस। रीगनागरे मम जन्म अभवत्, किन्तु अहम् दक्षिण राष्ट्रयायां वसामि अधुना। धातु विषये मया परिशोधनं कृतम्। राष्ट्रदेशे वर्षचतुष्टये संस्कृत सम्बन्धीनि दश पुस्तकानि मया मुद्रपितानि। विशालम् इदं विश्वम्, अनेका च भाषा। केवलं भारते द्विशताधिकाः भाषाः सन्ति। तासु भाषासु अत्यन्तं संकीर्णं मधुरां च भाषाम् अहं चित्तवान्। राष्ट्रदेशे संस्कृतासक्तौ पुनरुत्थानं दृश्यते अधुना। कादचिदस्माकं स्वीया पूर्णनागरी महाविष्यातीति मन्ये। हरि ओम्।